शतकम श्लोका 3 और 4। न मे द्वेष रागौ न मे लोभ मोहौ मदो नैव मेनैव मात्सार्य भावः न धर्मो न चार्थो न कामो न मोक्षश चिदानन्दरूपश शिवोहम् शिवोहम्। न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थं न वेदो न यज्ञाः अहम् भोजनं नैव भोज्यं न भोक्ता चिदा।